नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं सप्तविंशः सर्गः। माल्यवन्निवासः। अभिषिक्ते तु सुग्रीवे प्रविष्टे वानरे गुहाम् आजगाम सह भ्रात्रा रामप्रस्रवणं गिरिम्। शार्दूलमृगसङ्गुष्टं सिंहैर्भीमरवैर्वृतं नानागुल्मलतागूढं बहुपादपसङ्कुलं। वृक्षवानरगोपुच्छैः मार्जारैः च निषेवितं मेघराशिनिभं शैलं नित्यं शुचिजलाश्रयं। तस्य शैलस्य शिखरे महती मायतां गुहां प्रत्यगृह्णदवासार्थं रामसौमित्रिणा सह। कृत्वा च समयं सौम्यः सुग्रीवेण सहानगः कालयुक्तं महद्वाक्यम् उवाच रघुनन्दनः। विनीतं भ्रातरं भ्राता लक्ष्मणं लक्ष्मीवर्धनम् इयं गिरिगुहारम्या विशालायुक्तमारुता। अस्यां वसाव सौमित्रे वर्षरात्रमरिन्दम गिरिशृङ्गमिदं रम्यम् उन्नतं पार्थिवात्मजं। श्वेतापि कृष्णताम्राभिः शिलाभिरुपशोभितं नानाधातुसमाकीर्णं धरीनिर्जरशोभितं। विविधैर्वृक्षषण्डैश्च चारुचित्रलतावृतं नानाविहगसङ्गुष्टं मयूररवनादिदं। मालतीकुन्दकुल्मैश्च सिन्धुवारकुरण्टकैः कदम्बार्जुनसर्जैश्च पुष्पितैरुपशोभितम्। इयं च नलिनीरम्या फुल्लपङ्कजमण्डिता नातिदूरे गुहायानौ भविष्यति नृपात्मजम्। प्रागुदप्रवने देशे गुहा साधु भविष्यति पश्चाच्चैवोन्नता सौम्य निवातेयं भविष्यति। गुहाद्वारे च सौमित्रे शिला समतला शुभा श्लक्ष्णा चैवायता चैव भिन्नाञ्जनचयोपमा। गिरिशृङ्गमिदं ताद पश्य चोत्तरतः शुभं भिन्नाञ्जनचयाकारम् अम्बोदरमिवोत्थितं। दक्षिणस्यामपि दिशि स्थितं श्वेतमिवाम्बरं कैलासशिखरप्रख्यं नानाधातुविभूषितं। प्राचीनवाहिनीं चैव नदीं वृषमकर्दमां गुहाया पूर्वतः पश्य त्रिकूटे जाह्नवीमिव। चम्पकैस्तिलकैस्तालैः तमालैरधिमुक्तकैः पद्मकैः सरलैश्चैव अशोकैश्चैव शोभितां। वाणीरैस्तिनिशैश्चैव वगुलैकेतकैर्दवैः हिन्तालैस्त्रिटैर्नीपैः वेत्रकैकृतमालकैः तीरजैः शोभिता भाति नानारूपैस्ततस्ततः वसनाभरणोपेता प्रमदेवाभ्यलङ्कृता। शतशपक्षिसङ्गैश्च नानानादैर्विनादिता अन्योन्यम् अतिरक्तैश्च चक्रवाकैरलङ्कृता। पुलिनैरतिरम्यैश्च हंससारससेवितैः प्रहसन्तीव बाध्येषां नारी सर्वविभूषिता। क्वचिन्नीलोत्पलैश्चन्ना बाधिरक्तोत्पलैः क्वचिदाबाधिशुक्लैश्च दिव्यैः कुमुदकुड्मलैः। पारिप्लवशतैर्जुष्टा बर्हिणक्रौञ्चनादिता रमणीया नदी सौम्य मुनिसङ्गैर्निषेविता। पश्य चन्दनवृक्षाणां पङ्क्तिसुरचिता इव ककुभानां च दृश्यन्ते मनसेवोदिता समम्।
अहोऽसुरमणीयोऽयं देशशत्रुनिषूदन दृढं रंस्याव सौमित्रे साद्भद्रनिवसावहै इदश्च नातिदूरे सा किष्किन्धा चित्रकानना सुग्रीवस्य पुरी रम्या भविष्यति नृपात्मज गीतवादित्रनिर्घोषः श्रूयते जयतां वर नर्तदां वानराणां च मृदङ्गाडम्बरैः सह लब्ध्वा भार्यां कपिवरः प्राप्य राज्यं सुहृद्वृतः ध्रुवं नन्दति सुग्रीवः सम्प्राप्य महतीं श्रियम् इत्युक्त्वान्यवसस्तत्र राघवः सह लक्ष्मणः बहुदृश्यतरी कुञ्जे तस्मिन् प्रस्रवणे गिरौ सुसुके बहुद्रव्ये तस्मिन् हि धरणीधरे वसतस्तस्य रामस्य रतिरल्पापि नाभवत् हृतां हि भार्यां स्मरतः प्राणेभ्योऽपि गरीयसि उदयाभ्युदितं दृष्ट्वा शशाङ्कं च विशेषतः आविवेशनतं निद्रां निशाशु शयनं गदं तत्समुद्देन शोकेन बाष्पोपहतचेतसं तं शोचमानं काकुस्तं नित्यं शोकपरायणं तुल्यदुग्गो ब्रवीद् भ्राता लक्ष्मणोऽनुनयन् वचः अलं वीरव्यतां गद्वा न त्वं शोचितुमर्हसि शोचतो व्यवसीदन्ति सर्वार्था विदितं हि ते भवान् क्रियापरो लोके भवान् दैवपरायणः आस्तिको धर्मशीलश्च व्यवसायी च राघव न ह्यव्यवसितः शत्रुं राक्षसं तं विशेषतः समर्थस्त्वं रणे हन्तुं विक्रमैर्जिह्मकारिणं समुन्मूलय शोकं त्वं व्यवसायं स्थिरं कुरु ततः स परिवारं तं निर्मूलं कुरु राक्षसम् पृथिवीमपि काकुस्थ ससागरवनाचलां परिवर्तयितुं शक्तः किं पुनस्तं हि रावणं शरत्कालं प्रतीक्षस्व प्रावृत्कालोऽयमागतः ततः स राष्ट्रं सगणं रावणं त्वं वदिष्यसि अहं तु खलु ते वीर्यं प्रसुप्तं प्रतिबोधये दीप्तैराहूदिभिः काले भस्मच्छन्नमिवानलं लक्ष्मणस्य तु तद्वाक्यं प्रतिपूज्य हितं शुभं राघवः सुहृदं स्निग्धम् इदं वचनमब्रवीन् वाच्यं यदनुरक्तेन स्निग्धेन च हितेन च सत्यविक्रमयुक्तेन ददुक्तं लक्ष्मण त्वया एष शोकपरित्यक्तः सर्वकार्यावसाधकः विक्रमेष्वप्रतिहतं तेज प्रोत्साहयाम्यहं शरत्कालं प्रतीक्षिष्ये स्थितोऽस्मि वचने तव सुग्रीवस्य नदीनां च प्रसादम् अनुपालयन् उपकारेण वीरस्तु प्रतिकारेण युज्यते अकृतज्ञो प्रतिकृतः हन्ति सत्त्ववतां मनः अदैव मुक्तप्रणिधाय लक्ष्मणः कृताञ्जलिस्तत्प्रतिपूज्य भाषितम् उवाच रामं स्वभिरामदर्शनं प्रदर्शयन् दर्शनमात्मनः शुभं यथोक्तमेतत्तव सर्वमीप्सितं नरेन्द्रकर्ता न चिराद्धरीश्वरः शरत्प्रतीक्षक्षमतामिमं भवान् जलप्रपादं रिपुनिग्रहे धृतः नियम्य कोपं प्रतिपाल्यतां शरत् क्षमस्वमाशां चतुरो मया सह वसाचलेऽस्मिन् मृगराजसेविते संवर्धयन् शत्रुवते समुद्यमाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे माल्यवन्निवासो नाम सप्तविंशः सर्गः। श्रीदाशरथाय विद्महे
सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात् जानकीकान्तस्मरणं जय जय राम राम।